Panii mă duc unii în de aici, n-ai? Panii părinților, două de aici? ओम् सद्गुरुकोट निवासि राजा

i

वक्तव्यस्त लंसितं समस्त लोक विग्रहं विनिमोद मोहं हे मकिन्की नारजलपति काशिका पुराणी नातकाल भेरवंबजे धर्मसेतु बाल कम धर्ममार्ग नाशिकाल भेरवंबजे वाहनसर्व नाराध्वं काशिका पुराणी नातकाल भेरवंबजे इति समेत वाचार्यस्य काल भेरवश्चम्पं गुरुनामसीरस्कू

निज प्रदात्री धात्री समस्त जगता वाक्यदात्री पञ्चत्रिकोणने खलु सामरसे आदेत शक्तिनिग्रे स्मितिभिपरितां प्रातः स्मरामि वसुत्र सरोच मध्ये ब्रह्मादिमात्रो वसुभैरव भैरवीति इन्द्रान्द्रविजकृति हविताम्

श्रीपादराजं शरणं प्रपदे श्रीपादराजं शरणं प्रपदे श्रीमरराजं शरणं प्रपदे श्रीमदनन्द श्रीविभूषित अप्पलक्ष्मी नरसिंहराजा जय विजयी भव श्रीमदनन्द श्रीविजयी भव

जय विजयी भव दिगविजयी भव श्रीमदखण्ड श्रीविजयि भव सुमती नन्दन हर हरिनन्दनेव प्रभुपादा जय विजयी भव दिगविजयी भवति मदखण्ड श्रीविजयी भवति कापुरा नित्यविहारा मधुमति दत्ता मङ्गलरूपा जय विजयी भवति श्रीमदखण्ड श्रीविजयी श्रीपादराजं शरणं प्रपदे श्रीपादराजं शरणं प्रपदे श्रीपादराजं शरणं प्रपदे श्री श्रीस्वामीरा श्री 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 स्वामी च मत श्री स्वामी श्री स्वामी च श्री स्वामी च श्री स्वामी च श्री स्वामी च श्री स्वामी मत श्री स्वामी च श्री स्वामी मत श्री स्वामी च श्री स्वामी च

श्री स्वामी समर्थ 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 श्री स्वामी समर्थ

श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री समर्थ श्री समर्थ गायत्री मंत्र घेते ॐ तस्य पितुर् वरेण्यं भर्गो देवस्सदी महीन्त्यो यौना प्रचोदयात् ॐ तस्य पितुर्वरेण्यं भर्गो देवस्सदि महीन्त्यो यौना प्रचोदयात् ॐ तस्य पितुर्वरेण्यं भर्गो देवस्सदि मही तिरो यौना प्रचोदयात् ॐ तस्य पितुर्वरेण्यं भर्गो देवसरि मही तियो यौना प्रचोदयात् ं भर्गो देवस धीमहिं दियो योना प्रचोदयात् ॐ तस्य वितुर्वरेण्यं भर्गो देवस्यं दियो योना प्रचोदयात् ॐ तस्य तस्यं भर्गो देवस्यं दिवो योना प्रचोदयात् ॐ तस्य पितुर् वरेण्यं भर्गो देवस्यं दियो यौना प्रचोदयात् ॐ तस्य वितुर्वरेण्यं भर्गो योना दियो

ॐ तस्य पितुर् वरेण्यं भर्गो देवस्य धियो यो न प्रचोदयात् ॐ तस्य पितुर्वरेण्यं भर्गो देवस्य धियो यो न प्रचोदयात् ॐ तस्य पितुर् वरेण्यं भर्गो देवस्य धीमहिं धियो यो न प्रचोदयात् ॐ तस्य पितुर् वरेण्यं भर्गो देवस्य धीमहिं धियो यो न प्रचोदयात् ॐ तस्य पितुर् वरेण्यं भर्गो देवस्य धीमहिं

ઓ માય રીમ રીમ ચામડાએ વિચે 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 આ પરમાત્માનું જીવનત્ર કહે છે ઓ ઓમ ધમ્મા સ્વામીય ચામયે સુગન્ધી ंदना मृत्यो मोक्षे ओम त्रंबक यजा सुगंधी पुष्टिवर्धन वंदना मृत्यु मोक्षे मृता ओम त्र्यंबके सुगंधि पुष्टिवर्धन उर्वाकमेवंद मृत्यो मोक्षे मृत ओम त्रंबकमजा सुगंधि पुष्टिवर्धन उर्वाकमेवंद मृत्यो

ंदना मृत्यो मोक्षे मृता ओम त्रंभक यजा सुगंधी पुष्टिवर्धन वंदना सुगंधी पुष्टिवर्धन गुर्वना मृत्यो मोक्षे मृता ओम त्रंभक यजा सुगंधी पुष्टिवर्धन गुर्वन

ओम श्री चैतन्य गौरक्षाय नमः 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 ओम श्री मधुमति सावर स्वाहा

ம்ரகடகசன జృత పరిసరాంశే గృత నమః నాషన ఓ రంగగడగ సేనాగసదమంతనే జృత పరిసరాంశే గృత నమః నాషన ఓ రంగగడగ సేనాగసదమంతనే ఓ రంగగడగ సేనాగసదమంతనే జృత పరిసరాంశే గృత పాపం अन्यथा पाप विध्वंसं दवेद कोटि पुण्यता शरमात्मानं संदानं पापं धरति कोटिशा अन्यथा पाप विध्वंसं दवेद कोटि पुण्यता शरमात्मानं संदानं पापं धरति कोटिशा अन्यथा पाप विध्वंसं दवेद कोटि पुण्यता सर्वांनी ताळ बसायचे आपले दोन्ही हात मांडीवर ठेवायचे डोळे बंद करून घ्यायचे पुरुषजित्त अष्टमंत लावतात स्त्रियाजित्त अधिमुकू लावतात अशा ब्रुकटी माध्यमात श्री स्वामी समर्थ महाराजांचं दोन मिनटं ध्यान करायचंय ध्यान करत असताना इतर कोणतेही विचार मनात आणायचे नाहीये ध्यान येऊन सुरू श्री स्वामी समर्थ महाराज की जय श्री गुरुदेव दत्त श्री महाराज त्र्यम्बकेश्वर महाराजकी चार्थना गुरु ब्रह्मा गुरुरविष्णुः गुरुरदेवो महेश्वर गुरुर साक्षात् ब्रह्मा तस्मै श्री श्रीगुरुवे नमः श्री स्वामी समर्थ महाराज की जय